हरि ओम भद्रं कर्णेभिः शृणुयाम देवा भद्रं पश्यन्ताः स्थिरैरङ्गैस्तुष्टुवागुंसस्तनु निर्विषेणैते विहितं यदायुः ओम हरि ओम नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं खल्विदं ब्रह्मासि त्वं साक्षात् आत्मासि नित्यम् एकं वस्मि सत्यं वस्मि अवत्वं माम् अवतारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानुचानमवशिष्याम् अपश्चात्तात् अपुरस्तात् अवच उत्तरातात् अवदक्षिणातात् अवच ऊर्ध्वातात् अवाधरातात् सर्वतो मां पाहि पाहि समन्तात् त्वं वाङ्मयस्त्वं चिन्मयः त्वम् आनन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्द अद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगं त्वत्तो जायते सर्वं जगदं त्वत्तिष्ठति सर्वं जगं त्वयि लयमेष्यति सर्वं जगं त्वयि प्रत्येति त्वं भूमिरापो अनलो अनिलो नभः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वं कालत्रयातीतः त्वं देहत्रयातीतः त्वं मूलाधार स्तोषि नित्यं त्वं शक्तित्रयात्मकः त्वां योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मा त्वं विष्णुः त्वं रुद्रः त्वं इन्द्रः त्वं अग्निः त्वं वायुः त्वं सूर्यः त्वं चन्द्रमास्त्वं ब्रह्मभूर्स्वरूपं गणादिं पूरम् उच्चार्य वर्णादिं तदनन्तरम् अनुस्वारा परतरः अर्धेन्दुलसितां तारेण रुद्धम् एतत्त्वमनुस्वरूपं गकार पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारस्यन्त्यरूपं बिन्दु उत्तररूपं नादसन्धानं संहितासन्धि सहसा गणेशविद्या गणकर्षि निषद्गायत्री छन्दः श्रीमहागणपतिर्देवता ॐ गं गणपतये नमः ॐ एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात् ॐ एकदन्तं चतुर्हस्तं पाशं अङ्कुशधारणम् अभयं वरदं हस्तर्बिभ्राणं भूषकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणं अच्युतम् आविर्भूतं सुसृष्ट्यादौ प्रकटे पुरुषाक्षरम् एवं ध्यायति यो नित्यं स योगी योगिनां वरः ओम नमो व्रातपतये नमो गणपतये नमः प्रमथपतये नमस्ते लंबोदराय एकदन्ताय विघ्नविनाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः ओम ऋद्धिबुद्धिसहिताय श्री महागणाधिपतये नमः।